अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् वार्ताप्रसारणे। अथ प्रमुखाः वार्ताः। परीक्षा पे चर्चा इत्येतस्मै कार्यक्रमाय सर्वाधिकं पञ्जीकरणं। साम्प्रतं यावत् 4 कोटितः अधिकछात्राः प्रधानमन्त्रिणा नरेन्द्रमोदिवर्येण समं संवादाय प्रदर्शितवन्तः उत्साहम्। देशे प्रथमं तावत् आंकिकीयरीत्या भविष्यति 2027तमे वर्षे आयोजयिष्यमाणा जनगणना। प्रथमे चरणे ऐषमः एप्रिल मासतः सेप्टेम्बर मासान्तं यावत् भविष्यति गृहाणां गणना। पश्चिमबंगाले भाजपा इत्येतस्य दलस्य राजनीतिकगतिविधयः तीव्राः। संघटनेन सम्बद्धेषु प्रकरणेषु विचारार्थम् अद्य प्रभृति भाजपा इत्येतस्य दलस्य अध्यक्षस्य जेपी नड्डा वर्यस्य पश्चिमबंगाल यात्रा। वैश्विक राजनीतेः स्थिरतायै भारत फ्रांस देशयोः सम्मिल्य कार्यकरणं महत्वपूर्णम्। पेरिस नगरे फ्रांस देशीयेन स्वीय समकक्षेण समं कृते समुपवेशने विदेशमन्त्रिणः डॉक्टर एस जयशंकरस्य वक्तव्यम्। षट्षष्टि अन्ताराष्ट्रीय संघटनेभ्यः पृथक् भविष्यति संयुक्त राज्य अमेरिका देशः। राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः प्रेसिडेन्शियल मेमोरेंडम इत्यत्र पत्रे कृतवान् हस्ताक्षरम्। अन्ते तावत् भारतस्य अंडर-19 इत्यायुवर्गस्य दलस्य अफ्रीका देशे भव्यं प्रदर्शनम्। तृतीये एकदिवसीये क्रिकेट द्वन्द्वे भारतेन 33,200 धावनाङ्कैः पराजितम् अफ्रीका दलम्। वैभव सूर्यवंशी प्रतियोगिता श्रृंखला नायकः संवृत्तः। साम्प्रतं वार्ताः विस्तरेण। छात्रैः समं प्रधानमन्त्रिणः नरेन्द्रमोदिनः लोकप्रियस्य संवादकार्यक्रमस्य परीक्षा पे चर्चा इत्येतस्य नवमे संस्करणे सम्मेलनार्थं देशस्य छात्रेषु महान् उत्साहः दृश्यते। माइगव इत्यत्र वेबपटले साम्प्रतं यावत् परीक्षा पे चर्चा इत्येतस्यां प्रतियोगितायां सहभागितां कर्तुं 4 कोटितः अपि अधिकं पञ्जीकरणानि जातानि, यद्धि विगतापेक्षया सर्वाधिकम् अस्ति। कार्यक्रमे सहभागितां कर्तुं 6 कक्षातः 12 कक्षापर्यन्तं छात्राः एतस्मिन् कार्यक्रमे सम्मेलनार्थं जनवरी मासस्य 11 दिनाङ्कं यावत् पञ्जीकरणं कर्तुं शक्नुवन्ति। प्रधानमन्त्रिणः नरेन्द्रमोदिवर्यस्य इस्राएल देशस्य प्रधानमन्त्रिणः बेंजामिन नेतन्याहु इत्येतस्य च मध्ये दूरभाषिकः संवादः समाचरितं गतः। एतां सूचनां प्रधानमन्त्री नरेन्द्रमोदी सामाजिके सञ्जालपटले एक्स इत्यत्र प्रकाशितवान्। प्रधानमन्त्री लिखितवान् यत् अहं स्वीयमित्रेण प्रधानमन्त्रिणा बेंजामिन नेतन्याहु इत्येतेन समं वार्तां समाचर्य तस्मै अथ इस्राएल देशस्य जनतायै नववर्षस्य शुभकामनाः प्रदाय प्रसन्नताम् अनुभवामि। आवाभ्यां नववर्षे भारत इस्राएल रणनीतिक सहभागितायाः सुदृढीकरणपरेषु उपायेषु चर्चा कृता। प्रधानमन्त्री अग्रे कथितवान् यत् आवाभ्यां क्षेत्रीयेषु स्थितिविषयेषु अपि विचाराणाम् आदानप्रदानं कृतम्। अथ आतंकवादस्य विरोधे इतोपि अधिकं दृढीकरणपरेण संकल्पेन समम् अग्रे वर्धनार्थं समन्वितसंकल्पः पुनः प्रकाशितः। नवदिल्ल्याम् उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः प्रसिद्धलेखकस्य प्रोफेसर हिण्डोल सेनगुप्तस्य पुस्तकं सिंग डांस एंड लीड इत्येतत् विमोचितवान्। अत्र अवसरे केन्द्रीय जलशक्तिमन्त्री गजेन्द्र सिंह शेखावतः अथ ग्लोबल इत्येतस्य हरे कृष्णाभियानस्य अध्यक्षः मधु पण्डितदासः अपि उपस्थितौ आस्ताम्। अवधेयं यत् उक्तं पुस्तकं सत्पुरुषस्य प्रभुपादस्य जीवनशिक्षासु केन्द्रितम् अस्ति, यद्धि प्राचीन भारतीय दर्शनस्य व्याख्यां करोति। अत्रान्तरे
उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः कथितवान् यत् भारतेन विज्ञानशिक्षादिषु सर्वेषु अपि क्षेत्रेषु प्रगतिः कृता अस्ति। उपराष्ट्रपतिः इतोपि कथितवान् यत् प्रभुपादस्य शिक्षाः अस्मभ्यम् अनुशासनस्य महत्त्वपूर्णां शिक्षां ददति। एताः शिक्षाः वर्तमानसमाजे अपि प्रासङ्गिकाः सन्ति। India has always been a civilizational leader of the world from the ancient times. Yes, from the Upanishad to the Bhagavad Gita, from the Bhakti movement to the modern reformers, our tradition has consistently emphasized the leadership rooted in values, service, and inner discipline. Outer discipline is required for the betterment of the society. But if you want the society to be more responsible, then it requires the inner discipline, which is a must. देशे प्रथमं तावत् आंकिकीयरीत्या 27 वर्षे तत्र आयोजयिष्यमाणायै गणनायै तत्र गणना एप्रिल मासस्य प्रथमे दिनाङ्के समारप्स्यते। प्रथमे चरणे ऐषमः एप्रिल मासतः सेप्टेम्बर मासान्तं यावत् गृहाणां गणना भविष्यति। पश्चिमबङ्गाले भाजपा इत्येतस्य दलस्य राजनीतिकगतिविधयः तीव्राः जायमानाः सन्ति। एतस्मिन् क्रमे संघटनेन सम्बद्धेषु प्रकरणेषु विचारार्थम् अद्य प्रभृति भाजपा इत्येतस्य दलस्य अध्यक्षस्य जेपी नड्डा वर्यस्य पश्चिमबङ्गालयात्रा समारभते। विदेशमन्त्री डॉक्टर एस जयशंकरः कथितवान् यत् फ्रांस देशः भारतस्य सर्वपुरातन रणनीतिकसहभागिषु एकतमः अस्ति। अतः वैश्विकराजनीतेः स्थिरतायै भारत फ्रांस देशयोः सम्मिल्य कार्यकरणं महत्त्वपूर्णमस्ति। विदेशमन्त्री इतोपि कथितवान् यत् डॉक्टर एस जयशंकरः पेरिस नगरे फ्रांस देशीयेन स्वीय समकक्षेण समं कृते समुपवेशने उक्तवक्तव्यं प्रकाशितवान्। Discussions were largely centered on three issues: India-European Union relations, the Indo-Pacific, and the Ukraine conflict. One context for doing so is the deepening engagement that we have with Europe. It is reflected in a collective endeavor with Brussels, but it is also sustained by efforts from individual European member states. As these conversations advance and cooperation deepens, it is natural that we have smaller group interactions that support this larger direction, and I think that is what we see today. भारतीय जनता पार्टी इत्येतस्य दलस्य प्रवक्ता सुधांशुः त्रिवेदी गतदिने सोमनाथ मन्दिरस्य जीर्णोद्धारप्रकरणम् अभिलक्ष्य देशस्य प्रथमप्रधानमन्त्रिणः जवाहरलाल नेहरू इत्येतस्य दृष्टिम् आलोचितवान्। सुधांशु त्रिवेदी कथितवान् यत् भाजपा इत्येतस्य दलस्य पंडित जवाहरलाल नेहरू इत्येतेन समं न कथमपि व्यक्तिगतविरोधः अस्ति, परं तस्य सैद्धान्तिकदृष्टिकोणेन अथ व्यावहारिक निर्णयैः अस्ति। विशेषतः तैः निर्णयैः यैः खलु देशस्य सांस्कृतिकैकताः स्वीकृतः निरीक्षेतेन सम्बद्धाः अवर्तन्त। भारत के प्रथम प्रधानमंत्री श्री जवाहरलाल नेहरू जी से हमारा कोई व्यक्तिगत विरोध नहीं है। जो विरोध है वो सैद्धांतिक और व्यवहारिक है। जैसे श्री नरेंद्र मोदी जी एक व्यक्ति नहीं है, एक अधिष्ठान है, उसी प्रकार जवाहरलाल नेहरू जी एक नेता नहीं है, बल्कि एक विचार के प्रतीक हैं। और वो विचार भारत के लिए कितना भयावह और खौफनाक था। जो मानसिकता उस समय थी वही मानसिकता आज दिख रही है। मुस्लिम लीगी मानसिकता से प्यार, क्योंकि गठबंधन है, और माओवादी चीन की कम्युनिस्ट पार्टी से करार और सनातन हिंदू धर्म पर भीषण प्रहार, जो तब था वही अब है। तीर्थराजे प्रयागे ऐषमः माघमेलकं भव्यतया समायोज्यमानम् अस्ति। पवित्रे संगमे स्नानार्थं सहस्रभक्ताः आगच्छन्ति।
राज्यसर्वकारस्य अनुमानमस्ति यत् अस्मिन् वर्षे प्रायः 12 15 कोटि भक्ताः संगमधरायां प्राप्स्यन्ति। भक्तानाम् अत्यधिकसंख्यां निध्याय उत्तरप्रदेशारक्षिबलेन सुविधाभिः सममेव प्रयागे सुदृढा सुरक्षाव्यवस्था अपि उपकल्पिता अस्ति। प्रयागराजस्य अपरायुक्तः अजयपालः एकीकृतकमण्डलनियन्त्रणकेन्द्रात् मेलासम्बद्धायाः सुरक्षायाः स्थितौ दृष्टिं सन्धारयति, येन श्रद्धालवः कथमपि असुविधां नैव अनुभवन्तु। प्रयागराज में इस समय माघ मेला जो चल रहा है, जिसका शुभारंभ 3 तारीख को पौष पूर्णिमा के साथ पहले मुख्य स्नान के साथ हुआ है, तो इसमें हमारे जो ICCC है, इंटीग्रेटेड कमांड एंड कंट्रोल सेंटर है, इसमें हमारे जो पब्लिक अनाउंसमेंट सिस्टम, हमारा वायरलेस सिस्टम, एज वेल एज जो हमारे CCTV कैमराज हैं, जिसमें AI एनेबल्ड कैमराज हैं, या हमारे ड्रोन्स हैं, सभी की फीड को यहाँ पे इंटीग्रेट किया गया है। और यहाँ से जो मेले का हर कोना कोना है, वहाँ पे सतर्क दृष्टि रखी जा रही है। छत्तीसगढ़ राज्यस्य नक्सल प्रभाविते सुकमा जनपदे सुरक्षाबलैः महती सफलता प्राप्ता। एतदनु गतदिने 26 माओवादिनः आत्मसमर्पणं कृतवन्तः। एतेषु 7 महिलाः अपि सन्ति। आत्मसमर्पणं कृतवन्तः माओवादिनः माड़ संभागं समेत्य सुकमा इत्यादिषु विभिन्नेषु क्षेत्रेषु सक्रियाः आसन्। अथ ओडिशा सुकमा माड़ क्षेत्रादिषु अनेकेषु स्थलेषु नक्सलघटनासु संलग्नाः आसन्। सुकमा स्थलस्य आरक्ष्यधीक्षकः किरण चव्हाणः उक्तवान् यत् सर्वे अपि आत्मसमर्पणं कृतवन्तः माओवादिनः शासनस्य पुनर्वासनीतेः लाभं प्राप्स्यन्ति। असौ अवशिष्टेभ्यः माओवादिभ्यः उक्तवान् यत् ते अपि हिंसामार्गं परित्यज्य आत्मसमर्पणं कुर्वन्तु। आज जिला सुकमा में पुलिस और CRPF द्वारा जो लगातार नक्सल अभियान चलाए जा रहे हैं, उसके अलावा जिले में जो कैंप खोले गए हैं, उससे प्रभावित होकर आज 26 नक्सलियों ने आत्मसमर्पण किया है। इस 26 नक्सलियों में 7 महिला नक्सलियों का भी समावेश है। इन 26 नक्सलियों पे 64 लाख का इनाम घोषित किया गया है। जो नक्सली आत्मसमर्पित किए हैं उसमें PLGA बटालियन नंबर 1, उसके अलावा प्लाटून नंबर 4 कमांडर दक्षिण बस्तर डिवीजन, उसके अलावा कंपनी नंबर 3, कंपनी नंबर 7 जो नक्सलियों की विविध संगठन है, उन संगठनों की ये नक्सली है। इस मौके पे मैं सभी नक्सलियों से ये अपील करना चाहता हूँ कि जल्द से जल्द आत्मसमर्पण करके छत्तीसगढ़ शासन की जो पुनर्वासित नीति है उसका लाभ उठाएं। संयुक्त राज्य अमेरिका देशः 66 अन्ताराष्ट्रीय संघटनेभ्यः पृथक् भविष्यति इति राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः प्रेसिडेन्शियल मेमोरेंडम इत्यत्र पत्रे हस्ताक्षरं कृतवान्। क्रीडावार्तायां भारतस्य अंडर-19 इत्यायुवर्गस्य दलस्य अफ्रीका देशे भव्यं प्रदर्शनं दृष्टिङ्गतम्। तृतीये एकदिवसीये क्रिकेट द्वन्द्वे भारतेन 33,200 धावनाङ्कैः अफ्रीका दलं पराजितम्। एतस्यां श्रृङ्खलायां वैभव सूर्यवंशी तत्र क्रीडानायकः संवृत्तः। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।